ब्रह्मशब्दस्य इदानीं किञ्चित् विस्तरेण कथनीयं। ब्रह्मशब्दस्य साक्षात् अर्थस्तु महान् इत्यर्थः। ब्रह्मशब्दस्य पुरतः महान्। महान् नाम द्विधा भवति। एकस्मिन् आपणे महत् पात्रमस्ति, अल्पं पात्रमस्ति। अल्पपात्रापेक्षया महान्, सापेक्षं महान्। इदानीं सर्वापेक्षया ताम्रं महान्। अस्माकं किं भवति बुद्धौ, महान् इत्युक्ते अल्पं वर्तते इति भवति किल। अल्पं नास्ति, सर्वमपि तदेव। तदानीं किं भवति, महान् अल्पम् इति उभयमपि यद् व्याप्य तिष्ठते तद् महान् इति भवति। तत् किं स्यात्, कारणं स्यात्। कार्यं परिच्छिन्नं, कारणं महत्, एवम् अर्थः भवति। इदानीं ब्रह्म इत्युक्ते महान् इत्यस्य अर्थः अपरिच्छिन्नम् इत्यर्थः। एवम् अर्थः भवति। इदानीं पुनः प्रश्नः भवति, अपरिच्छिन्नं नाम परिच्छेदो नास्ति। कुत्र, ब्रह्मणि। अन्यत्र परिच्छेदो अस्ति वा, ब्रह्मणि नास्ति। ब्रह्मणः अन्यत् किमस्ति, प्रपञ्चः। प्रपञ्चे परिच्छेदो अस्ति इति अध्यारोप्य तत्र तादृशपरिच्छेदो नास्ति इत्युच्यते। अन्यथा कुत्रापि परिच्छेदः नास्ति इत्युक्ते अपरिच्छिन्नशब्दोऽपि न शक्यते प्रयुक्तम्। सत्यं न अत्र लोकबुद्ध्या परिच्छिन्नं वर्तते, किन्तु अस्मिन् लोके एव तद् अपरिच्छिन्नं वर्तते, अन्यत्र वर्तते इति न। परिच्छेदः कुत्रापि वर्तते इति अध्यारोप्य अस्माभिः किं भवति, एकं वस्तु अन्वेष्टुं प्रवृत्तस्य परिच्छेदात्मकमेव अस्माभिरन्विष्यते। तादृशं न भवति, तथा न भवति। परिच्छेदात्मकानि वस्तूनि ब्रह्म न भवन्ति इति निषेधः। तर्हि परिच्छेदात्मकानि वस्तूनि सन्ति इति कृत्वा किल वक्तव्यं। नैव सन्ति चेत् अपरिच्छिन्नशब्दोऽपि न शक्यते। अतः एकया दृष्ट्या अपरिच्छिन्नशब्दे किञ्चित् अध्यारोपः वर्तते। न तथैव वाक्य उपदेशक्रमे कथं भवति, परिच्छेदः यत्र नास्ति तद्ब्रह्मैव वक्तव्यम् इति प्रवृत्तम्। यस्मिन् ब्रह्मणि देशतः कालतः वस्तुतः परिच्छेदो नास्ति तद्ब्रह्म इति वक्तुं प्रवृत्तम्। किन्तु तस्मिन् वाक्ये किं भवति, देशतः कालतः वस्तुतः परिच्छेदो अन्यत्र वर्तते इति अध्यारोप्य किल एतत्र नास्ति इति वक्तव्यम्। अन्ततो गत्वा किं, तत्रापि वस्तु न सन्ति। अपवादप्रधानम्। अध्यारोपं विना शब्दप्रयोगो न भवति, अपवादस्यैव प्राधान्यम्। अन्यदेकं पदं दर्शयिष्यामि। एकस्मिन्नेव शब्दे अध्यारोपश्च अपवादश्च। अन्यं शब्दं दर्शयामि, ब्रह्मज्ञेयमिति वदति। ब्रह्म कथं ज्ञेयम् अस्ति, ब्रह्मज्ञेयमजं नित्यम् इत्यस्ति। एतज्ज्ञेयं गीतासुपि ज्ञेयम् इत्यादि शब्दाः। इदानीं ज्ञेयशब्दस्य अर्थद्वयं भवति। ज्ञातुं शक्यं ज्ञेयम्, अवश्यं ज्ञातव्यं ज्ञेयम्। अत्र ब्रह्मज्ञेयम् इत्यत्र कोऽर्थः, यद्यद् ज्ञातुं शक्यं तज्ज्ञेयम् इत्यर्थः न, अवश्यं ज्ञातव्यं मनुष्येण ब्रह्मणि एतदेव ज्ञातव्यमिति ब्रह्मज्ञेयमित्युक्तं। मुमुक्षुणा इत्येव अर्थः। मुमुक्षुणा नाम मया सर्वं ज्ञेयम् इति यः चिन्तयति, मया सत्यमेव ज्ञेयमिति यः चिन्तयति, तेन ब्रह्मज्ञेयमित्युक्तम्। इदानीं ब्रह्मणि ज्ञेयत्वम् अध्यारोपितं। ज्ञेयवस्तुषु ब्रह्म नास्ति, ब्रह्म न भवति ज्ञेयं। ब्रह्म सर्वदा ज्ञातुः प्रत्यगात्मा। तथापि श्रुतिः किं करिष्यति, एकदा अत्र बहिः अन्यदन्यत् ज्ञेयं वर्तते अन्विष्यते मुमुक्षुणा, अन्यत्र मा भवति ब्रह्मैव ज्ञेयमिति इतरत्र ज्ञेयत्व अपवादार्थं ब्रह्मणि ज्ञेयत्वम् अध्यारोपितम् इति वदामः। ब्रह्मणि ज्ञेयत्वम् अध्यारोपितं,
इतरत्र ब्रह्मणो अन्यत्र ज्ञेयत्व अपवादाय ज्ञातं वा एतद् किं भवति एकं वाक्यं वदामि एवम् अर्थः नास्ति चेत् अस्माभिः अयं सम्प्रदायः सर्वत्र अस्माकं काण्ट्रडिक्षन् भवति किमर्थम् ईश्वरः सर्वदेशेषु भूतेषु देशेषु तिष्ठति इति एकत्र वदति न कर्तृत्वं न कर्माणि इति अन्यत्र वदति सर्वभूतेषु अहं स्थितः इति वदति सर्वभूतानि च मयि स्थितानि इत्यपि वदति किमेवं सर्वभूतेषु स्थितश्चेत् परिच्छिन्नः सर्वभूतानि तत्र स्थितश्चेत् व्यापकः स व्यापको वा परिच्छिन्नो वा एकं वस्तु अणुर्बृहत् कृशस्थूलः भवति वा दीर्घश्च इदानीं पश्यतु दीर्घं ह्रस्वम् इति चिन्त्यताम् एकमेव उभयमपि स्यात् कथं स्यात् अभवत् इति अस्माकं तर्कः भवति इति वदामः तदस्ति कथं भवति तद् अनुभवेन एतत् सापेक्षं समीचीनं किन्तु एकं वस्तु दीर्घमपि ह्रस्वमपि भवति न उभयमपि एकमेव स्यात् फलसः उभयत्र व्यापकः इदानीम् अहं दीर्घं काष्ठं दारु इति चिन्त्यताम् अत्र दारु इति वदामि अहम् एकं दारु वर्तते तद् ह्रस्वमपि अस्ति दीर्घमपि अस्ति ह्रस्वेष्वपि व्याप्तं दीर्घेष्वपि व्याप्तं केवलं दारु नापि दीर्घं नापि ह्रस्वं ज्ञातं वा एकम् आपणं गच्छति बृहत् पात्राणि सन्ति अल्पानि पात्राणि अपि सन्ति यन्मूलं रूपमस्ति तद् बृहदपि अस्ति अल्पमपि अस्ति नाम बृहत् पात्राणि अयोमयानि वा ताम्रमयानि वा रजतमयानि वा चिन्त्यतां तद् मूलं कारणम् एकं भवति किल तद् मूलं कारणं दीर्घमपि भवति अल्पं बृहदपि भवति अल्पमपि भवति वस्तुतो न दीर्घं नापि अस्माकं ऐन्स्टीन् सिद्धान्ते सर्वाणि सापेक्षकानि इति वदन्ति वेदान्तसिद्धान्ते तावत् सर्वं निरपेक्षकं सापेक्षकं किमपि नास्ति निर्गुणमपि भवति सगुणत्वमपि तत्रैव अध्यारोप्यते निर्गुणत्वमपि अध्यारोप्यते निर्गुणत्वमपि अध्यारोप्यते कुतः अन्यत्र गुणाः सन्ति इति किल तत्रैव भवान् बुद्धिमान् सगुणत्वं भवति इति न सगुणत्वमपि अध्यारोप्यते निर्गुणत्वमपि अध्यारोप्यते अतः विष्णुसहस्रनामे अणुर्बृहत् कृशस्थूलो गुणभृत् निर्गुणो महान् इत्यादि अस्ति गुणभृत् निर्गुणः अणुश्च बृहश्च कृशश्च स्थूलश्च एक एव पदार्थः कृशेष्वपि अनुप्रविष्टः स्थूलेष्वपि अनुप्रविष्टः इदानीं पृथिवी चिन्त्यता पृथिवी स्थूलशरीरेपि अस्ति कृशशरीरेपि अस्ति पृथिवीदृष्ट्या पृथिवी स्थूला वा कृशा वा उभयमपि सैव वस्तुतो उभयमपि न एवं यद्यद् व्यापकमस्ति तत् सर्वत्र व्याप्तं चेत् तदपि एतदपि अत एव सामान्यं तावत् विशेषेषु व्याप्यते एतत् मया यतः उक्तम् इत्युक्ते बहवः अस्मान् वर्णयति एष सम्प्रदायज्ञः केवलं यथागतं करोति भवतः परम्परा का किं भवति प्रस्थानं वा इत्यादिकं बहुधा चिन्तयति वयं तु वदामः भाष्यकारस्यैव परमं प्रस्थानं शाङ्करं भाष्यम् अस्माकं प्रमाणम् अङ्गीकुर्मः एकं वदामः न केवलं शाङ्करं भाष्यम् अस्माकं स्वानुभवश्च स्वानुभवः शाङ्करभाष्यं च अङ्गीकृत्य शाङ्करभाष्यशास्त्राणि उदाहृतानि अतः अध्यारोपापवादक्रमेणैव उपदेशः शाङ्करभाष्ये दृश्यते गौडपादैरपि उक्तं सुरेश्वराचार्यैरपि उक्तम् एतत् त्रयाणां यो उपदेशः स्वानुभवश्च यदि अध्यारोपापवादेन आलोच्यते तदानीं शास्त्रेषु परस्परं विरोधः अथवा आचार्यवाक्ये सन्देहः सर्वं परिहृतं भवति एवं पदाध्यारोपः वाक्येषु एवमेव वाक्येषु कथमित्युक्ते तद्दूरे तद्वन्तिके इत्यादि अस्ति किल कथं दूरे अन्तिके दूरमिति तदेव उच्यते अन्तिकमिति तदेव उच्यते अतः तद्देवे तद् अनेजदेकं मनसो जवीयः इति उच्यते अनेजदेकं किञ्चिदपि न कम्पते मनसो जवीयः कान्ट्रडिक्षन् एतत् विवेकः कुत्रापि न गच्छति सर्वत्र
एवम् उपनिषत् किं करिष्यति कथञ्चित् अध्यारोपापवादेन तस्य मनसि तदेकं प्रविष्टं स्यात् इति एव उपदिशति अत्रैव प्रक्रियाध्यारोपः अन्यथा वक्ष्यामि अन्यथा अत्र पाठः मध्ये तिष्ठति मम इष्टतमो विषयः कः अध्यारोपापवादक्रमेणैव उपदेशः श्रोतव्यः अन्यः क्रमः नास्ति एष एव सम्प्रदायः मम वाक्यं न भाष्यवाक्यं गीतासु 13 अध्याये तथा हि सम्प्रदायविदां वचनम् अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्चते इति सर्वतः पाणिपादं तस्मिन् प्रसंगे सर्वतः पाणिपादं तत् सर्वतोऽखिशिरोमुखं सर्वतः श्रुतिमं लोके सर्वमानते तिष्ठति सर्वेन्द्रियगुणाभासं पूर्वत्र सर्वतः श्रुतिमं सर्वतः पाणिपादं तदिति उक्तम् उत्तरस्मिन् श्लोके इन्द्रियाणि सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं पूर्वोक्तस्य उत्तरस्य विस्मरणं कृष्णस्य कथं भवति तथा न वस्तुतः यदि विद्यन्ते इन्द्रियाणि तस्यैव तस्य तु न कानिचन इन्द्रियाणि विद्यन्ते एवं नाम रूपञ्च अस्ति इति अभ्युपगम्यते नामरूपे कस्य ब्रह्मण एव यदि ब्रह्मणि नामरूपे विद्यते नैव एवम् अध्यारोप्य अपवादः एवं सर्वत्र उच्यते एतत् अवश्यं ज्ञेयं यत्र यत्र भवद्भिः अत्र कः अध्यारोपापवादः इति पृच्छ्यते तत्र वर्णयिष्यामि पदे पदे वर्णयिष्यामि चेत् पाठः तत्रैव तिष्ठति नैव दत्तम् अग्रे अग्रे जाता न ब्रह्मविदाप्नोति परम् इत्यस्ति किल तत्र बहु अध्यारोपापवादः वाक्याध्यारोपस्य उदाहरणं सम्यक् अस्ति पश्यतु ब्रह्मविद् परं ब्रह्म आप्नोति परं नाम परं ब्रह्म आप्नोति इत्यस्ति अत्र तु मनुष्यबुद्धिमनुसरत् मया सर्वम् आप्तव्यमिति अस्ति अतः आप्नोति इति शब्दः अत्र प्रयुज्यते ब्रह्मविद् ब्रह्म यः ब्रह्म ज्ञातवान् सः परं ब्रह्म आप्नोति आप्नोति नाम वस्तुतः नैव आप्नोति आत्मैव ब्रह्म किम् आप्तव्यं तथापि श्रुतिः अध्यारोप्यते ओ कुत्रापि गत्वा किमपि प्राप्तव्यम् एतत् प्राप्तव्यमिति मनुष्यबुद्धौ अस्ति किल सर्वं मया सम्पादनीयम् आप्तव्यमिति तत्तु ज्ञानेनैव भवति न कर्मणा नापि भावनया अतः विद् इत्युक्तं ज्ञानेनैव आप्नोति सत्यं प्राप्तिः नाम सत्यरूपा प्राप्तिः ज्ञानेन आभासरूपा प्राप्तिः कर्मणा उपासना आभास नाम कल्पना तत्र न भवति एवम् अत्रापि आप्नोति इति लोकबुद्धिम् आप्तव्यमिति लोकबुद्धिम् अध्यारोप्य ब्रह्मवित् आप्नोति अन्यथा कर्मणा पुण्येन कर्मणा नाप्नोति उपासनादिं नाप्नोति इति तेषाम् अपवादः ब्रह्मवित् अत्रापि ब्रह्मविदेव आप्नोति ब्रह्म उपास्य न ब्रह्मज्ञानमात्रेण अत्रापि एकः अपवादः अस्ति ब्रह्मज्ञानं न तु पूजनं वा भावनं वा अत्र अस्माभिः सूक्ष्मेक्षिकया बहुधा यदि दृश्यते तदानीं ज्ञायते बहु कष्टम् अहम् एकं वाक्यं वदामि अस्मिन् देशे एवम् अध्यारोपापवादक्रमेण उपदेष्टारः एको वा द्वौ वा त्रयः न सन्ति न कोऽपि जानाति ते किं वदन्ति एकतः अध्यारोपाः भवन्ति अनन्तरम् अपवादं तथा नास्ति प्रत्येकस्मिन् पदे वाक्ये प्रक्रियास्वपि एवम् अध्यारोपापवादः इति दर्शनीयः अहम् अग्रे अग्रे यदा यदा अवकाशो भवति अहं दर्शयिष्यामि यदग्रे गच्छामः एवम् उपायस्य नाम उपदेशक्रमस्य उपेयनिष्ठतां ब्रह्मनिष्ठतां दर्शयति श्रुतिः स एष नेति नेति इति श्रुत्या अत्र श्रुत्या एव अयम् उपदेशक्रमः दर्शितः कुत्र कुत्र इति वदामि तैत्तिरीयके यतो वाचो निवर्तन्ते अनन्तरं केनोपनिषदि अन्यदेव तद्विदितात् अतो अविदितादधि तत्र समीचीनमस्ति अत्र बृहदारण्यके स एष नेति नेति श्रुत्या एव अयम् उपदेशक्रमः सूचितः भाष्यकारैः स्पष्टमुक्तः अतः परं ये पाठयन्ति किन्तु
केवलपठनेन न ज्ञायते। आचार्य एव ओ एवमस्ति उपदेशक्रमः इति दर्शनीयः। अन्यथा केवलं पठने किं भवति, पुस्तकं किम् अन्यथा जातं न परिमार्जयति वा, न किञ्चित् करोति। अत एव तद्विज्ञानार्थम् अन्यथा दुर्भाग्ये गच्छति। शास्त्रे शास्त्रमपि अन्यथा जानाति, शङ्करमपि अन्यथा जानाति, स्वात्मानमपि अन्यथा जानाति, लोकमपि अन्यथा जानाति, सर्वथा नश्यति। अत एव अयं क्रमः अवश्यम् अस्माभिः ज्ञेयः। इदानीम् एवं हि श्रुतिवाक्यशतैः सबाह्याभ्यन्तरम् अजम् आत्मतत्त्वम् अद्वयम्। एवं हि श्रुतिवाक्यशतैः भाष्यकारस्य आत्मस्वरूपम् अजं तदेव प्रधानम्। आत्मस्वरूपम् अजं, सबाह्याभ्यन्तरम् अजं, बाह्यं वा अन्तरं वा न किञ्चित् जायते अजं। तद् आत्मतत्त्वम्, आत्मनः यथार्थं स्वरूपम् आत्मतत्त्वमिति। तत्त्वमित्यस्य गीतासु विवरणं कृतं तत्त्वदर्शिभिः इत्यत्र। तदिति सर्वनाम सर्वञ्च ब्रह्म तस्य भावः तत्त्वं तत्त्वं द्रष्टुं शीलं येषां ते तत्त्वदर्शिनः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिनः एकत्र नासतो विद्यते भावः इत्यत्र। तत् भाष्यकारेणेव वर्णितं तत्त्वदर्शिनः। तत्त्वं नाम यथार्थं स्वरूपमिति शक्यते। किं भवति, आत्मशब्दप्रयोगे संस्कृते पुल्लिङ्गः भवति, तत्त्वशब्दप्रयोगे नपुंसकलिङ्गं। कदाचित् श्रुतिः अजम् इति आरभ्यते, तदानीम् अजम् आत्मा इति न भवति। किं कर्तव्यम्, अजम् आत्मतत्त्वम् एकं पदम्। अस्माकमपि कदाचित् क्लेशो भवति, क्लेशेन वयं रूपमिति योजयिष्यामः। इदम् अस्य रूपमिति योज्यते भाषाभिज्ञानम्। ओ नपुंसकलिङ्गं रूपं साधु भवति। तत्तु चातुर्येण भाष्यकारः महान्, तस्य ज्ञानम् अनन्तम्। अजम् आत्मतत्त्वम् अद्वयं न ततोऽन्यदस्ति। आत्मनो अन्यत् किमपि नास्ति। अस्मिन् प्रपञ्चे यद्यत् कल्पितं सर्वम् आत्मन्येव, आत्मा केवलः परमार्थः इति निश्चितम्। एतद् पूर्णतया निश्चितं एतावता ग्रन्थेन। प्रपञ्चोपि कल्पितः, अत्र उपाधिरपि कल्पितः, केवलः जीवस्तु परमात्मैव, तदेव परमं सत्यमित्युक्तम्। युक्त्या च अधुना एतदेव पुनर्निर्धार्यते। इतः परं केवलया युक्त्या, युक्तिर्नाम अनुभवस्य उपपादनम्, अनुभवेन सह उपपादनं, केवलस्तर्कः। इदानीम् एकैकस्य श्लोकस्य वर्णनं बहु समीचीनश्लोकः। सतो हि मायया जन्म, सतो हि नाम विद्यमानस्य यद्विद्यते तस्य मायया जन्म। मायया नाम आभासान्तररूपेण वयं वदामः किल, फारं चेञ्ज् भवति वस्तु अन्यं न भवति इति। फारं चेञ्ज् भवति इत्यस्य वयं वदामः अन्यथा अवभासते। फारं कदापि नास्ति वस्तुनि। अस्माकं क्लेशः कुत्र इत्युक्ते निरवयवं चैतन्यरूपं ब्रह्म आत्मा, तत्र सावयवं विकारिजगत् अवभासते। बहु कष्टमिदं सम्बन्धः। साम्यं चेत् भाष्यकारः पृच्छति, साम्यं चेत् सुलभेन शक्यते मूलं ग्राहं। बहु वैषम्यमस्ति आत्मस्वरूपस्य च जगद्रूपस्य च वैषम्यं नाम बहु विलक्षणं। तद् जगत् एवमस्ति, आत्मतत्त्वं पश्यामः तथा। तस्मात् आत्मना कीदृशं जगत् कथमिदम् इति अस्माकं भ्रान्तिः। श्रुतिः कथयति तत्र कल्पितमिति निश्चयता, उत्पन्नमिति चेत् कथम् उत्पन्नमिति प्रश्नः। नोत्पन्नम् अवभासते, कल्पनामात्रं तदानीं युज्यते। कल्पनायास्तु नियमो नास्ति, उत्पत्तेस्तु नियमः। क्षीरेणैव दधि भवति न तु शिखराभिः। अतः एवमुक्तं युक्त्या च अधुना एतदेव पुनर्निर्धार्यते। युक्तिः कथं, यदि श्लोकः पठ्यते, गौडपादानां श्लोकः अनुभवस्य अत्यन्तं सामीप्यं। यदि जन्म भवद्भिः आग्रहेण अभ्युपगम्यते, विद्यमानस्य अन्यथा उपासना चिन्त्यता। सतो हि मायया जन्म युज्यते न तु तत्त्वतः। तत्त्वतः नाम यथार्थतया जायते इति न भवति। कुतः इत्युक्ते तत्त्वतो जायते यस्य जातं तस्य हि जायते। विद्यमानं वस्तु जायते इत्युक्ते जन्मना किं भवति, अस्ति, जातमेव। विद्यमानं
जातं भवति, जातं तस्य जायते तथैव भवति। अतः विद्यमानस्य जन्म यथार्थतया न भवति, मायया भवति। एतदेव इदानीम् अस्माकम् अद्वैतस्य अयमेव सम्प्रदायः। विद्यमानं चैतन्यं मायया अन्यथा जगद्रूपेण अवभासते। एका प्रक्रियामाश्रित्य अन्यथा करिष्यामि। इदानीं समयो नास्ति, मम मनसि अस्ति एकस्मिन् दिने अवश्यम् अवस्थात्रयप्रक्रिया युष्माभिः दर्शनीयानि। तत्र कदा अवकाशो भवति, कथं भवति न जाने। अवस्थात्रयप्रक्रिया अनुभवस्य अत्यन्तं सामीप्यम्। एकान्ते उपविश्य मननं कर्तुं बहु रमणीया प्रक्रिया। यतोहि अन्येषु अनुभवेषु कुत्रापि अनुभवः प्राप्तव्यः। अवस्थात्रय अनुभवे अप्रयत्नेन जाग्रत्, अप्रयत्नेन निद्रा, अप्रयत्नेन स्वप्नः, तत्र अनुभवस्य अपेक्षा नास्ति। केवलम् अनुभवस्य किं कुर्मः, परस्परं संयोजनं कृत्वा अमृतं मत्स्येमः। इदं तत्त्वम् आगतं, तद् बहु समीचीनमस्ति। अस्मिन् दिने यदि भवेत् चेत् कर्तुं शक्यमासीत्। अस्मिन् दिने पाठः आरब्धः, एकस्मिन् दिने तदर्थमेव सार्धैकघण्टा अवस्थात्रयप्रक्रिया एव उच्यते। सावधानं श्रोतव्यं, प्रश्नोत्तरक्रमेण। यतोहि युष्माकमपि जाग्रतः अनुभवः नास्ति इति न, स्वप्नानुभवो नास्ति इति न, तथा निद्रानुभवस्तु पाठकाले एव भवति। विशेषतो वेदान्तेषु, वेदान्तपाठकाले सर्वदा अयं किमिति स्वप्नं बहु समीचीनमस्ति। अतः अन्यथा कथयिष्यामि, यदि यस्मिन् दिने भवन्तः आगच्छन्ति तस्मिन् दिने अवश्यं तद् अनुत्वा अहं न गमिष्यामि। यदि गच्छति एकस्मिन् दिने भानुवासरे विरामः अन्वेषामि चेत् एतदर्थं मया दीयते। प्रायेण मम इदानीं वदामि, पठितुम् इच्छा नास्ति। मम शिष्यस्य महती इच्छा, तस्य तुष्यतु दुर्जनं न्यायः इति। दुर्जनः सद्यते एव न्यायः। बहु कष्टं भवति। मम स्वभावः कुत्रापि कुतूहलं नास्ति। अनन्तरं मुखतः कस्यापि प्रशंसां न करिष्यामि। ओ एष कथमस्ति इति अन्ये पृच्छन्ति, बहु समीचीनमस्ति। मम हृदयस्य वञ्चना जानामि, कुत्रापि किमपि नास्ति। आत्मतत्त्वमेकमेव अत्यन्तं परमं सुन्दरमिति। इदं कथमासीत्, बहु समीचीनं नास्ति चेत् स चिन्त्येत। अतः एकः दूरवाणीं कृत्वा ग्रामे बहु समीचीनं, वस्तुतो मम इष्टमासीत्, देव्याः दर्शनम् अपेक्षितमेव। अथापि अटनमस्ति किल, अटनं शरीरं न सह एकान्ते सुखमास्यतां परतरे चेतः समाधीयताम्। गङ्गाघटे वा कुत्रापि एकान्ते सुखम् उपविश्य परमात्मनि चेताञ्जलीयते, आनन्दः भवति। मनुष्यस्य सर्वदा अपेक्षा आरब्धा। तत्र एतत् स्यात् सदा अग्राह्यमेव चेत् असदेव आत्मतत्त्वमिति। इदानीम् अग्राह्यं नाम इन्द्रियैः ज्ञातुं न शक्यते। ग्रहीतुं शक्यं ग्राह्यं, न ग्राह्यम् अग्राह्यं। ग्रहीतुं नाम बोद्धुमित्यर्थः। अस्माकं कन्नडभाषायाम् अस्ति, ग्रहणं नाम दृढतया अवगमः। तस्य भवतः ग्रहणम् अभवत् वा, ग्रहणं चन्द्रग्रहणमिति न, ग्रहणं बुद्धेः अवगमो अभवत्। ग्रहणं तदेव अग्रहणम्, अन्यथाग्रहणं, संशयग्रहणं, सम्यग्रहणं। ग्रहणं नाम ज्ञानमित्यर्थः। एवम् अग्राह्यमेव चेत् यद् आत्मतत्त्वम् अन्तः अनुभवरूपेण वर्तते किल, अस्माकं साक्षी केनापि इन्द्रियेण नैव गृह्यते। बहिर्नैव एवमेव इति निर्देष्टुं न शक्यते। एतत् एवमस्ति, इदं तु सुलभम्, एतदेवमस्ति, इदमेतत्। यत् ग्राह्यं तत् वर्णयितुं शक्यम्, एतत् अग्राह्यं। तर्हि असदेव आत्मतत्त्वम्। आत्मतत्त्वं नास्ति भोः, केवलम् एते शब्देन खेलन्ति। शब्देन खेलन्ति नाम प्लेइङ्ग् आफ् वर्ड्स् इति आङ्ग्लभाषया प्रयसन्ति। तस्मात् किमपि नास्ति, केवलं शब्देन क्रीडन्ति। एवं तथा अत्र आक्षेपः। आत्मतत्त्वं किमपि नास्ति, तन्न नाम तथा न कार्यग्रहणम्। अस्माकं कार्येण कारणस्य ज्ञानं भवति।
केवलं कारणमिति दर्शयितुं कुत्रापि न शक्यते। इदं सम्यक् मनसि निधेयं। यदि किमपि दर्शनीयं कार्यद्वारा कारणस्य ज्ञानं यत्किञ्चिदस्तु। इदानीं मृदानीयताम् इत्युक्ते केवलं कारणं वर्तते न शक्यते आनेतुं, किमपि कार्याकारणेन आनीयते चेत् अयः आनीयताम् इत्युक्ते किम् आनीयते? सुवर्णम् आनीयताम् इत्युक्ते किम् आनीयते? सुवर्णं नाम केनापि आकारेण दर्शनीयं। दर्शयतु इदम् इत्युक्ते विकारेणेव किल प्लास्टिक् दर्शयति इत्युक्ते आसन्देन दर्शयति। केवलं प्लास्टिक् कुत्र भवति? केनापि आकारेणैव कारणस्य ज्ञानम्। अतः अत्रापि केवलस्य आत्मनः कार्यमिदं वर्तते। कार्यद्वारा कारणस्य ग्रहणं भवति। कार्यं नाम आकारः इत्यर्थः। नामरूपेण अवभासते किल। अस्माकं भगवान् एकम् उपकारं कृतवान्। स्वयं सर्वदा आत्मत्वेन स्थितश्चेत् तस्य ज्ञानं कस्यापि न भवति। प्रपञ्चे सर्वत्र सर्वरूपेषु सर्वनामसु च प्रविष्टैव तस्यैव ग्रहणं स्यात्, किन्तु अभिज्ञानम् अस्माकं नास्ति। यथा केषाञ्चित् अभिज्ञानं न भवति, पित्तलमेव सुवर्णमिति अन्यथा मन्यन्ते, एवं सर्वत्र व्याप्तोपि सर्वदा स्थितोपि परमात्मना अभिज्ञानं नास्ति। अतः कार्यग्रहणं तस्य उदाहरणं यथा सतः मायाविनः मायाजन्मकार्यं भाष्यकारः पदे पदे मायावी मायामुत्पादयति, मैजिक् करोति किल। सः सर्वदा किमपि एवम् उत्पादयति। मायाविषये माया उत्पद्यते वा? माया तु वस्तुतो नास्ति, मायावी विद्यते किल। मायाविनः मायायाश्च कार्यकारणभावो वा निमित्तनैमित्तिकभावो वा? मायावी करोति। अत्र रोप् इत्यस्ति किल, तत् पूर्वं प्रसिद्धमासीत्। स किं करोति स्म, एवं हस्तं कृत्वा एवं क्षिपति स्म आकाशे। तत्र रज्जुः सर्वदा एवं वदति, साक्षात् एवं तिष्ठति, स्वयमेव द्वितीयो भवति। रज्जुं गृहीत्वा उपरि गच्छति, उपरितः आक्रोशते, हे युद्धं कुरु, युद्धार्थम् अहं सिद्धः इति। एषः खड्गं स्वीकरोति, सोऽपि खड्गम्। एक एव मायावी। अनन्तरं भूमिष्ठः तस्य छेदं करोति, हस्तौ पादौ शिरः सर्वं छित्त्वा पतन्ति। द्रष्टारः अय्यय्ययो किमेवं रक्तं पतितमिति बिभ्यति। वस्तुतो किमपि नास्ति, मायावी मायावी एव। किमपि रज्जुरपि नास्ति, उपरि गतोपि नास्ति, छिन्नमपि नास्ति, किमपि नास्ति। एवं म्याजिक् कुर्वन्ति इति शङ्कराचार्यैः लिखितम्। इदानीं कथं कुर्वन्ति अहं न जाने। सत्यं भाष्यकारेण दत्तं सर्वं। कश्चन महामायावी कल्कत्ता स्टेशन् एव नासीत्, सर्वकारः PC सर्वकारः स्टेशन् एव नास्ति इति दर्शितवान्। एकं भवता इदानीं घटिका कः कालः पश्यतु, इदानीं सम्यक् पश्यतु, 6:00। ओ 6:00 वा, पुनः पश्यतु, अष्टवादनं। क्षणेन एवं भवति किल। तत्र अस्माकं नियमः नैव शक्यते ज्ञातुम्, ऊहितुमपि न शक्यते। यथा केवलस्य एकाकिनः क्षुद्रः सा करोति चेत् बुद्ध्या न गृह्यते। महामायावी एषः। महामायावी नाम मायया युक्तः, वञ्चयितुं मायावी इति न। लोके मायावी शब्दः अन्यान् वञ्चयति इति न, अन्ये माम् अभिजानीयुः इति एवं दर्शयति। माया अस्य अस्ति इति माया। मायी मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरं। मायाविनं महेश्वरम् इति नास्ति। माया यत्र आभाति सः मायी, मायिनो मायिनः। तत्र या प्रकृतिर्नाम प्रपञ्चः। प्रपञ्चस्तु मायारूपः, मिथ्यारूपः। तस्य आधारभूतं किं? महेश्वरः। तदा श्वेताश्वेतपनिषदि अस्ति। एवं जगतः जन्म कार्यं गृह्यमाणं मायामिनमिव परमार्थसंतम् आत्मानम् एकं यत्र यत्र मायारूपं दृश्यते सर्वत्रापि तदास्पदभूतं परमार्थो विद्यते। निराधारस्य आभासो न भवति। निराधारस्य आभासः बौद्धा वदन्ति शून्यवादिनः। भवतः शून्यमिति एकम् आस्पदमिति उच्यते, अहं तद्विषये न जानामि, किन्तु आस्पदं विना एक आभासो न दृश्यते। कश्चन आस्पदः मृगीचिकायाः अपि तत्र मरुस्थानम् आस्पदं भवेत्।
सर्वस्यापि आस्पदं विना आभासो नास्ति। अत्र परमार्थः आत्मा अस्य जगतः आस्पदभूतः जगज्जन्म मायास्पदम् आत्मानम् अवगमयति। एतेन किमुच्यते? यस्मात् सतो हि विद्यमानात् कारणात् मायानिर्मितस्य हस्यादिकार्यस्यैव जगज्जन्म विद्यते। अत्र सतः इति विद्यमानात् इति पञ्चम्यर्थे गृहीतम्। अस्य श्लोकस्य द्विधा अर्थः कृतः। सतः इति पञ्चम्यर्थे अर्थस्तु विद्यमानात् कारणात्, यत्र यत्र अवभासः तत्र आस्पदभूतं कारणं किमपि विद्यते। अतः विद्यमानस्यैव अन्यथा अवभासः जन्म इति उच्यते। जन्म जन्म इत्युक्ते किं? किञ्चित् विद्यते तत्त्वं तदेव अन्यथा अवभासते। नैव विद्यते इति नास्ति। न असतः कारणात्, असतः नाम अविद्यमानात् कारणात् न किञ्चित् जन्म भवति, न तु तत्त्वतः एव आत्मनः जन्म विद्यते। वस्तुतः यद् आत्मा वर्तते तस्यैव रूपान्तरमिति नास्ति। स्वरूपं कदापि अन्यथा न परिणमते। स्वरूपस्य अन्यथा आकारो अस्माकं दृष्टिदोषः दृश्यते, अध्यासदोषः तत्र दृश्यते। वस्तुतः तथा न परिणमते। कः? आत्मा। एवं माया कारणस्य अन्यथा अवभासो भवति एकमुक्तम्। अथवा इति द्वितीयं व्याख्यानं। सतः विद्यमानस्य वस्तुनः रज्ज्वादये सर्पादिवत् माया जन्म विद्यते न तु तत्त्वतः। विद्यमानस्य इति षष्ठ्यर्थे, पूर्वं पञ्चम्यर्थे। कारणात् निमित्तात् आस्पदभूतात् किञ्चित् अवभासः भवति अविद्यमानम्। इदानीं सद्रूपादेव सच्छब्दस्य सद्रूपं ब्रह्म। एवं न तु तत्त्वतः सर्पादिवत् मायया जन्म युज्यते न तु तत्त्वतः। यथा तथा अग्राह्यस्यापि सत एव आत्मनः, सत एव आत्मनः इति सच्छब्देन अत्र आत्मा परामर्श्यते। रज्जुसर्पवत् जगद्रूपेण मायया जन्म युज्यते। इदानीं जन्म कथमपि योजनीयं। कुतः? मन्दबुद्धीनां जायते जायते इदं जानति, तत् सद्रूपमेव तथा जायते इति उच्यते। यस्य पुनः परमार्थसत् अजम् आत्मतत्त्वं जगद्रूपेण जायते वादिनः, कश्चित् वादी वदति परमात्मा एव जगद्रूपेण परिणमते जायते। इदानीं परमात्मा विद्यमानः, विद्यमानस्य इदानीं जन्मना किं भवेत्? विद्यमानता भवेत्। विद्यमानता नाम अस्तित्वम्। अस्तित्वं जन्मकारणं भवति। यस्य जन्म नास्ति तस्य अस्तित्वं नास्ति इति वयं, किन्तु ते वदन्ति यस्य जन्म अस्ति तस्य अस्तित्वं नास्ति। अस्माकं लोकाभिप्रायेण किं? यस्य जन्म अस्ति तस्य अस्तित्वम् अस्ति, किन्तु यस्य अस्तित्वम् अस्ति तस्य जन्म नास्ति। यस्य जन्म अस्ति तस्य अस्तित्वं नास्ति इति वेदान्तसिद्धान्तः। उल्टा हो गया। यतोहि जन्म जायते विद्यमाने किल, विद्यमाने किमर्थं जायते? एवं बहुधा पृष्टं। यस्य वादिनः नहि तस्य अजं जायते इति शक्यं वक्तुम्। अजम् इदानीम् एकं विद्यते इति उच्यते, तस्य जन्म नास्ति, तद् अजं भवति। अजं जायते, अनन्तरम् अजं चेत् न जायेत, विरोधः। ततः तस्य अर्थात् जातं जायते, जातमेव जायते, जातमेव जायते, तदपि जातं च। मम काचिदेका कुटुम्बिनी पृष्टवती, अस्य जगतः कारणं किम् उच्यते? तस्य कारणम् अन्यत् कारणात्, तस्य अन्यत् कारणं। किमर्थं भोः एवम् अनावस्थानं गम्यते? यदेव ईदृशं जगत् एवमेव अस्ति, कदापि नैव जातमिति चिन्त्यः, प्रकृत्या एव वर्तते इति उत्तरं। तथा न भवति, अत्र अनुभवो वर्तते जायते इति। एवमेव प्रकृतिः, कदापि प्रपञ्चो न जायते इति एषा युक्तिः न सङ्गच्छति। तेषां मते स्वाभाविकः प्रपञ्चः इति, किमपि कारणं नैव अन्वेष्टव्यम्, एवमेव प्रपञ्चः सर्वदा वर्तते। ततश्च अनवस्था जातात् जायमानः आधुनिकाः विज्ञानिनः, विज्ञानवादी विज्ञानेनैव ज्ञातं तस्यैव सत्यत्वं। सा प्रपञ्चः सर्वदा एवमेव वर्तते, कदाचित् जायते इति कारणम् अन्विष्यते चेत् कष्टेषः भवति। मीमांसकानां
यथा पूर्वम् अकल्पयत् धाता यथा पूर्वम् अकल्पयत् तत्सर्वम् अर्थादर्शने स्वीक्रियते यथा पूर्वम् अकल्पयत् धाता इति परमात्मा पूर्वं यथा तत्तु त्रिधा अस्ति भो सृष्टिविषये एका अनादि सृष्टिः पूर्वं पूर्वा सृष्टिः इति एकः पक्षः द्वितीयः पक्षः आदिसृष्टिः इति एकः अङ्गीकारः एक प्रथमतः एका सृष्टिः द्वितीयः पक्षः तृतीयः पक्षः एवमेव विद्यते कदापि सृष्टिर्नाभवत् इति तृतीयः पक्षः चतुर्थपक्षे एतत् जन्म तु नास्त्येव विद्यमानमेव अन्यथा अवभासते कुत्रापि जन्म न भवति एतेपि विज्ञानिनो वदन्ति एवमेव प्रपञ्चः विद्यते तत्र किमपि कारणं नास्ति इति ते वदन्ति किन्तु ते किञ्चित् अन्ततः प्रपञ्चस्य अन्ततः इदमस्य कारणम् इदमस्य निमित्तमिति अन्विष्यते अन्यथा न भवति इदानीं जलमस्ति जलं केनचित् कारणेन उत्पन्नं किल अथवा परमाणुना निर्भीमेन औष्ण्यं बहिरागच्छति तत्र जायते इति किल किञ्चित् जायते इति न शक्यते तेन उक्तं ते किं वदन्ति स्वयं प्रपञ्चः न जातः प्रपञ्चस्य अन्तः पुनः पुनः एकेन एकं जायते तेषां किञ्चित् वेद एवं चत्वारः पक्षाः सन्ति चिन्तयन्तु भवन्तः ततश्च अनवस्था जातात् जायमानत्वेन जातात् सर्वं जायते इति वदति जातात् जायते नाम पुनः तत्स्यापि अन्यत् कारणं तदपि जातात् जायते इति उच्यमाने किं भवति अनवस्था भवति अनवस्थाविषये ज्ञानं किल तत्र निष्ठा नास्ति तस्मात् अजमेकमेव आत्मतत्त्वम् अजमेकमेव विद्यमानम् अन्यथा अवभासते अयमेव सिद्धान्तः अस्मिन् श्लोके सतो हि मायया जन्म इति मन्दाधिकारिणाम् अनुग्रहाय उक्तं वस्तुतो जन्म नास्ति इत्येव सिद्धान्तः मन्दाधिकारिणः ये सन्ति ते जन्म पश्यन्ति तर्हि विद्यमानमेव अन्यथा अवभासते इति क्रियते असतः इदानीं वदति असतो मायया जन्म तत्त्वतोऽपि न युज्यते तत्त्वतो नैव युज्यते यदि शून्यम् असत् शशविषाणवत् अभावरूपं चेत् तत्र तस्मिन् माययापि जन्म न भवति तत्त्वतोऽपि न भवति उभयत्रापि जन्म न भवति असतो माययापि न भवति तत्त्वतोऽपि न भवति वन्ध्यापुत्रो न तत्त्वेन माययामपि जायते वन्ध्यापुत्रः तत्त्वेन जायते वा वन्ध्यापुत्रः कदापि नास्ति शून्यः इदानीं वन्ध्यापुत्रशब्दस्य अर्थः ज्ञातो वा यस्य सन्ततिर्न भवति सा माता इति अस्माकं स्त्रीषु माता इति शब्दः प्रयुक्तः यस्य पुत्रो नास्ति सा माता वन्ध्या इति अस्माकं दृष्ट्या सा माता तस्य पुत्रः नास्ति सा वन्ध्यापुत्रः कल्पितः वन्ध्यापुत्रः माययापि न जायते वस्तुतोऽपि न जायते वन्ध्यापुत्रः यथा अत्यन्तम् अभावः एवं शून्यं सैन्येश्वरी वदन्ति सामर्थ्यं खलु समासार्थं कल्पितसामर्थ्यं स च प्रश्नः व्यवहारः तयोः सम्बन्धः एव नास्ति कथमिति शशविषाणः वदति शशविषाणः इति वदन्ति शशस्य विषाणः कदापि नास्ति विषाणः अन्यत्र कल्पितः शशः अन्यत्र विद्यते तयोः शशविषाणयोः लोके सामर्थ्यं नाम आकांक्षा इत्यर्थः पदस्य पदेन आकांक्षा स्यात् दशरथपुत्रः पुत्रः कस्य दशरथस्य दशरथस्य कः पुत्रः एवं परस्परम् आपेक्षा चेत् दशरथपुत्रः भवति इदानीं वन्ध्यापुत्रशब्दे वन्ध्यायाः कः विनास्ति पुत्रः इति वक्तव्यं पुत्रस्य पुत्रः कस्याः वन्ध्यायाः इति भवितव्यं पुत्रः चेत् वन्ध्या न भवति वन्ध्या चेत् पुत्रो न भवति तथापि कल्पितं अन्यत्र पुत्रो भवति अन्यत्र वन्ध्या भवति तयोः समासः वन्ध्यापुत्रः सम्यक् पृच्छति भवन्तः असद्वादिनां वन्ध्यापुत्रो न तत्त्वेन माययामपि जायते अतः विज्ञानमपि वदन्ति शून्यान् न किञ्चित् जायते इदानीं ते नाम विस्मरामि वैट् फील्ड् मध्ये आसन् किल पवाडपुरुषाः वैट् फील्ड् नाम बेङ्गलूरु तस्य पुरुषः सः दिवङ्गतः
साईबाबा एवं कृत्वा एवं ददाति प्रसिद्धिप्रख्यातिरासीत् विज्ञानिनः आगत्य वयं परीक्षामः शून्यात् किमपि नोत्पद्यते इति आख्यानं सत्यं शून्यः नोत्पद्यते उत्पन्नमपि यदस्ति तत् शून्यमेव इति उक्तवान् शून्यादपि नोत्पद्यते वस्तुतः उत्पन्नमिति यदुच्यते तत् सर्वदा शून्यमेव उत्तमः तेषां तेभ्यः अङ्गलं ददाति सः धरति भवद्भिः दृष्टो वा सः भवता दृष्टः भस्मं ददाति वा एवं कृत्वा ते वदन्ति अत्र एकः स्यूतः वर्तते तत्र भस्मं वर्तते एवं कृत्वा एवं प्रयच्छति तद् हस्ते आगच्छति इति वदन्ति कथमागच्छति वा अहं तु नैव दृष्टवान् तं साधु लोके प्रख्यातिर्भवेत् बहवः अनुयायिनः स्युः तर्हि तत्र महत् किमपि भवितव्यमेव अन्यथा तादृशाः जनाः सर्वे मूढाः एकः मूढः स्यात् सर्वे बहवो जनाः तत्र गत्वा उपासना यथा कथञ्चिदस्तु सः एते साधवो भवन्ति भगवद्भक्ताः भवन्ति तस्य अनुयायित्वेन धर्मान् दानानि कुर्वते लोकहितं भवति किल एतत्तु परमं दृश्यते तस्य निन्दया किं प्रयोजनम् इति मम प्रश्नः अनन्तरं तस्मिन् प्रपञ्चे जगति बहु वैचित्र्यमस्ति वैचित्र्यं नाम एवमेव इति न शक्यते समुद्रे कुत्रचित् किं वदन्ति कार्मुडापः ट्रायङ्गल् बर्मुडा तस्मिन् स्थाने किमस्ति इति न केनापि शक्यते एतावता कालेन इत्युक्ते कियत् वैचित्र्यं स्यात् यदि विमानं गच्छति पतति यदि नौका गच्छति अन्तः गच्छति तर्हि किमस्ति इति न शक्यते अनन्तरम् एतदेकमस्ति किल विषं तस्य रुचिः का इति द्रष्टुं तत् किमस्ति सैनट् तस्य रुचिः का इति एवं जिह्वायां विधाय तत्र लेखितं भवति लेखनमपि न भवति अनुक्षणं तथा अतः जगति वैचित्र्यं वर्तते इति अभ्युपगन्तव्यं सर्वथा ओ नाहम् अभ्युपगच्छामि सर्वं तर्केण योजयामि चेत् स मूढः वस्तुतः नास्ति वा समुद्रे अन्तः करेण्ट् अस्ति वा इदानीम् अहम् एकं पृच्छामि बहूनि नक्षत्राणि सन्ति एकैकं नक्षत्रमपि सूर्यात् अतिरिक्तमिति वदन्ति सत्यं वा सूर्यादपि अतिरिक्तः प्रकाशः तेजांसिः एकैकमपि तादृशानि नक्षत्राणि अन्तरिक्षे कथम् उत्पन्नानि सूर्यादपि बहत्तराणि ज्येष्ठा नक्षत्रस्य एक प्रकाशः अत्र आगन्तुं बहूनि वर्षाणि भवन्ति ज्योतिर्वर्षाणि भवन्ति इति कथ्यते अहं वदामि एवं भवन्तः वदन्ति एषः कल्पना वा अनुभवो वा इति पृच्छामि तान् यद्यपि अनुभवः स्यात् अनुभवो नाम एवम् अनुभवः इति कष्टं लोके भाष्यकारः कथयति तत्र यस्तु यथा मया सामर्थ्यं तथा अन्येषामिति कल्पयति स तु मूढः जगति वैचित्र्यं वर्तते केचन भूमावपि उपविश्य बहूनि दिनानि समालोच्य अनन्तरम् उत्थाय आगच्छन्ति तेषां तत् सामर्थ्यं तथा नास्ति इति न शक्यते वक्तुं वयं तु तथा कर्तुं नेच्छामः अदृष्टत्वात् न हि विद्यापुत्रः माया तत्त्वतो वा जायते तस्मात् अत्र असद्वादो दूरते एव अनुपन्नः सः असत्कार्यवादः अस्ति किल कः तार्किकः सर्वथा अशुद्धः अविद्यमानात् किमपि उत्पद्यते अविद्यमानम् उत्पद्यते इति यो यो वदति स सर्वेपि तर्कतो दूरापन्नाः युक्तितः हीनाः तदेव भाष्यकारः किञ्चित् परिवर्तयति इति उच्यमाने नूतनं किमपि विना परिवर्तते वा नूतनं किमपि आगच्छति इति अभ्युपगन्तव्यं तावता विद्यमानम् आगतं विद्यमानमेव किञ्चित् नूतनं किञ्चित् किं रूपमपि न भवति किन्तु एवं वक्तुं शक्यते तत्र किमपि नागतं तस्माकं दृष्टौ तु आगतम् अहं कदाचित् एवं परिहासः गृहनिर्माणं करोति अस्माकं ग्रामे बहुभ्यः वर्षेभ्यः पर्वतेषु स्थितानि अश्मखण्डानि आनयति
आनीय नूतनमिति नदीषु प्रवाहः तत्र सिकताः सन्ति तदानयति नूतनमिति भूमौ स्थितानि अयः आनयति नूतनमिति किमेतत् नूतनं नाम कति वर्षाणि गतानि तत्सर्वम् असम्पन्नं कृत्वा नूतनं गृहं किं नूतनं गृहं वा सम्यक् बुद्धिमान् भवान् किमपि नूतनं नास्ति तस्माकम् आकारभेदः नूतनम् आकारभेदः नूतनं चेत् क्या किल उपविष्टस्य उत्थितस्य आकारभेदः भवति उपविष्टः अन्यः उत्थितः अन्यः इति भवति वस्तुतः परीक्ष्यमाणे विद्यमानमेव अन्यत्र विद्यते तथा दूरेण अत्र आगतं चेत् अयं नूतनो भवति वा किमपि नूतनमिति नास्ति विवेकेन पश्यतु आपाततः इदं नूतनं वस्त्रं कुतः नूतनं वस्त्रम् इति भवति इत्युक्ते तत्र कश्चन अस्माकम् आभाति ओ मृद्रूपेण आसीत् कार्पासरूपेण अनन्तरं तन्तुरूपेण अनन्तरं पुनः मृद्रूपतां गच्छति पुनः मृद्रूपतां किल गच्छति तदा अस्माकम् ओ इदम् आगतम् इति आदावन्ते च यन्नास्ति वर्तमाने तत्तथा एवम् उक्तम् इतः परं प्रक्रिया आरभ्यते कथं पुनः सतः मायैव जन्म इति उच्यते इदानीं सतो हि मायया जन्म इत्युक्तं सतः नाम सद्रूपा बीङ्ग् इति वदन्ति प्यूर् बीङ्ग् आङ्ग्लभाषया अस्ति न प्यूर् बीङ्ग् तस्मात् आपाद दृष्टिदोषात् अन्याः एताः जगति वर्तमानाः सर्वे पदार्थाः दृश्यन्ते कथं दृश्यन्ते इति तद् विवेकः करणीयः इदानीम् एकं चित्रं लिखामि पश्यामः भवतां कथमस्ति सामर्थ्यम् एतत् सर्वं परिमार्जनीयम् अद्वयं च द्वयाभासं श्लोकं पठन्तु अद्वयं च स्पन्दते मायया मनः यथा स्वप्ने द्वयाभासं स्पन्दते मायया मनः तथा जगद्द्वयाभासं स्पन्दते मायया मनः यथा स्वप्ने द्वयाभासं स्पन्दते मायया मनः तथा जाग्रद्वयाभासं स्पन्दते मायया मनः इदानीं प्रक्रिया आगता अद्य पूर्णतया न भविष्यति केवलं युष्माकं चिन्तनं यथा भवेत् तथा उदाहरणार्थं किञ्चित् वदामि एवं कुर्मः भागत्रयम् एवं भागत्रयं करोमि मध्ये किमपि न लिखामि न लिखामि चेत् तत् किं सा का अवस्था सुषुप्ति तत्र किमपि नास्ति अत्र लिखामि शरीरम् इन्द्रियाणि कारणेव लिखामि तत् पूर्णं लिखति मनः अनन्तरं प्रमाता अनन्तरम् अत्र उपरि देशः कालः क्रिया पदार्थाः जनाः एवमस्ति अस्य नाम किमपि करोतु भवान् एतत् सर्वं मिलित्वा एतत् किं जाग्रत् अत्र कालः अस्ति किल अत्र किञ्चित् भेदः दिनं दिने पुनः भागत्रयं दिवारात्रयः एवं लिख्यते इदानीं जाग्रत् एवमेव स्वप्नेपि पुनः लेखनीयम् स्वप्नः इति पुनः नैव लिखामि पुनः लेखिं मम आवश्यकं भावः इदानीं प्रश्नः जाग्रत् एतत् सर्वं मिलित्वा एकं नाम प्रपञ्चः इति अत्र सर्वं पश्यन् साक्षी वर्तते इति चिन्तयतु साक्षी नाम अहमेव साक्षी अन्यः न साक्षी नाम साक्षी सर्वस्य समानः अत्रापि सा एव अत्रापि स एव एतत् यथा अस्ति एवमेव अत्रापि अस्ति यथा जाग्रत् तथा
स्वप्नः स्वप्नः इति जागृतदृष्ट्या तत्रत्यदृष्ट्या तत्रापि एवमेव प्रपञ्चः पदार्थः क्रिया कालः देशः प्रमाता शरीरम् इन्द्रियाणि मनः एवं वर्तते। इदानीं प्रश्नः कः इत्युक्ते अत्रत्याः पदार्थाः अत्र आगन्तुं न शक्नुवन्ति वा स्वप्नस्थः पदार्थः वा स्वप्नस्थः प्रमाता वा शरीरं वा इन्द्रियं वा तत्र मनः वा तत्र आगच्छति वा न शक्नोति। प्रपञ्चः तत्र आगच्छति वा न। जाग्रत्प्रपञ्चः जाग्रदवस्थायामेव अवभासते तत्रैव निबद्धः किं वदामः कंट्रोल्ड् कन्फैन्ड् ततो अतिरिच्य तत्र आगन्तुं न शक्नोति। अत्र किमपि नास्ति मध्ये किमपि नास्ति तत्र पुनः तत् सर्वं लेखनीयं। किं भवति मम प्रश्नः अवस्था महती अवस्थायां प्रपञ्चः प्रपञ्चदृश्यं प्रपञ्चस्य अन्तः एते भागाः। इदानीं महान् कः अवस्था वा प्रपञ्चो वा कालदेशो वा महती अवस्था। इदानीं प्रश्नः दिने प्रातः जागृत् जागरिकामितावयव रात्रौ निद्रा पुनः रात्रावे क्षणमात्रं स्वप्नः एवम् अस्ति। रात्रौ निद्रा सुषुप्तिः लिखामि वा अस्तु सुप्तिः जागृत दिनेपि कल्पना अस्ति। एतत्तु एषा कल्पना जागृतावस्थान्तर्गत प्रपञ्चान्तर्गत कालान्तर्गत दिनमध्ये स्थिता ज्ञातं वा अत्रापि एवमेव अस्ति इति चिन्त्यताम्। इदानीं प्रश्नः भवन्तः बुद्धिमन्तः मम प्रश्नान् पृच्छन्तु। काले अवस्था वा प्रपञ्च न काले अवस्था उत्पद्यते वा अवस्थायां कालो दृश्यते वा अवस्थायां कालो वर्तते इति चेत् तर्हि प्रातः अहम् उत्तिष्ठामि रात्रौ स्वप्ने भवति वा न भवति। तर्हि इदानीं निर्णयः भवतामेव प्रपञ्चे अवस्था वा अवस्थायां प्रपञ्चो वा अवस्थायामेव प्रपञ्चः प्रपञ्चे अवस्था न स्वानुभवेन वक्तव्यं। म्यूचुवल् काण्ट्रडिक्षन् अस्ति अन्यः प्रष्टव्यो नास्ति। मम अवस्था मम एकस्यैव यथा मम स्वप्नः तत्र स्वप्नः अस्ति अहम् एकाकी पश्यामि अवस्था कल्प्यते न अवस्था कल्प्यते तत्र तु काले अवस्था कल्प्यते अवस्थायां कालो विद्यते इति अनुभवः। एका कल्पना एकस्य अनुभवः। अत्र पश्यतु स्वप्नप्रपञ्चो गतः स्वप्नः गतः चेत् किं भवति स्वप्नप्रपञ्चो गतः जाग्रद्गतश्चेत् जाग्रत्प्रपञ्चो गच्छति वा अस्माकं जाग्रत् नास्ति इति चिन्त्यताम्। अयं प्रपञ्चः नश्यति वा नैव नश्यति। अस्ति इत्यत्र किं प्रमाणं प्रपञ्चः विद्यते इत्यत्र प्रमाणम् उच्यताम्। क्षम्यतां प्रपञ्चः महान् प्रपञ्चस्य देशः देशे एकदेशः कश्चन ग्रामो वा तस्मिन् एकदेशग्रामे एक बिल्डिङ्ग् बेङ्क् तस्मिन् बिल्डिङ्ग् मध्ये कश्चन व्यवहारः जातः सः व्यवहारः तथैव अवशिष्यते वा प्रपञ्च एव गतः। बहवः प्रश्नाः सन्ति एवं चिन्त्यताम्। इदानीं प्रपञ्चः केन दृश्यते अन्तर्वर्ति अत्र अन्तर्वर्ति इति शरीरेण इन्द्रियेण मनसा दृश्यते वा अयं प्रपञ्चः शरीरेण ग्रहीतुं शक्यते यथा स्वप्नः स्वप्नस्य शरीरेण वा मनसा वा न शक्यते केवलेन बहिस्थितस्य साक्षिणा गृह्यते गृह्येत बहिस्थितः साक्षी गृह्यते साक्षी तावत् समानदृष्ट्या पश्यति साक्षिणः पक्षपातो नास्ति। इदानीम् अत्र प्रमाता एको वर्तते प्रमाता नाम द्रष्टा जीवः प्रमादो जीवः तस्य एते सङ्घाताः कार्यकरणसङ्घातः। इदानीं स जीवः कथयति जाग्रत् प्रपञ्चादहमत्र आगतः इति चिन्तयति वा
नैव चिन्तयति अत्रत्य पदार्थानेव सर्वान् तत्रापि कालः वर्तते दिनं वर्तते कुत्र स्वप्ने दिने तत्रापि त्रितयं भवति दिवारात्रिः तत्रापि जागृत स्वप्न सुषुप्ति कल्पना भवति इदानीम् अत्र यथा जागृत स्वप्न सुषुप्ति कल्पना स्वप्ने भी काले दिने जागृत स्वप्न सुषुप्ति कल्पना भवति इदानीम् उच्यतां रात्रौ सुषुप्तिर्वा दिवा वा अस्माकं सामान्यजनानां बुद्धिः अन्यथा शास्त्रदृष्ट्या अवस्था परीक्षा अन्यथा अत्र अनुभवेन अतएव श्रीचरणैः चत्वारः विषयाः प्रस्ताविताः अवस्थानां वैशाल्यम् एकः अवस्था परस्परम् असम्बद्धा सम्बद्ध अस्यावस्थायाः सम्बन्धः अस्याः नास्ति अस्याः सम्बन्धो अस्याः नास्ति एते पदार्थाः अत्र नागच्छन्ति तर्हि अत्र पदार्थाः अत्र नागच्छन्ति अत्र दोषः अस्ति चेत् जागृति आनेतुं शक्यते जागृति दोषां निधाय अहं स्वप्ने भक्ष्यामि इति चिन्तयति वा न शक्नोति एवं परस्परम् अवस्थयोः सम्बन्धो नास्ति अवस्थायां ये विद्यन्ते तामेव अवस्थाम् आश्रित्य वर्तन्ते अवस्था गता चेत् पुनः यदि स्वप्नः गतः स्वप्नस्थः जनाः विद्यन्ते वा जागृत् गता चेत् जागृतस्थः जनाः विद्यन्ते वा एक अस्माकं पक्षवत् इदानीं स्वप्नः गतः इदानीं वयम् अत्र स्थिताः इति भ्रान्तिः इदानीम् अस्माकं यद् दृश्यते अस्मिन् जागृति वयं स्थिताः इति जागृति स्थिताः वा जागृत् अस्मासु स्थिताः वा सम्यक् विचिन्त्यत स्वानुभवेन यदि विचिन्त्यते तत्त्वज्ञानमुद्भवति स्वप्ने भवति स्वप्नं पश्यामः एकाग्रतया भवति भिन्नः स्वप्नः भिन्नः जागृतावस्थायां स्वयमेव अनुभूयते स एव इत्युक्ते कः वदति स एव इति पृच्छामि इदानीं जागृतावस्थायां रात्रिर्भवति सुप्तिर्भवति स्वप्नः भवति अत्रापि रात्रिर्भवति सुप्तिर्भवति स्वप्नः भवति स्वप्नेपि उच्यते भवतः प्रश्नः कः इदानीं ह्यः जागृतावस्था आसीत् अत्र ह्यः जागृतावस्था आसीत् अत्रापि उच्यते ह्यः भवतां वर्गः आसीत् ह्यः भवतां वर्गः आसीत् अत्रापि अद्यापि जागृतावस्था अस्ति तद् स्वप्नेपि तथैव कथयति भवान् यत् कथयति ह्यः इति अद्य इति प्रातः इति स्वप्नेपि तथैव कथयति भो एतत् किं प्रयोजनं वैलक्षण्यमेव अहं पश्यामि अधुना जागृति उपविष्टः अहं स्वप्नं दृष्टवान् अस्मि अहम् इति स्मरामि सर्वत्रापि उपविष्टस्य एवं जागृति उपविष्टः स्वप्नं तत्रापि स्वप्नं परामर्शति एषा जागृतिः एषा जागृतिः न अत्र स्वप्ने उपविष्टस्य स्वप्नः इति अनुभवो न भवति कथम् अनुभवः एषा जागृतिः तत्रापि जागृति उपविष्टस्य एवमेव कथयति स्वप्नः अन्यासीत् इदानीम् एष जागृतिः कथं भवद्भिर्निर्मितम् एष स्वप्नः कृतो वा न किं लक्षणं किं जागृतः लक्षणं किं स्वप्नस्य लक्षणं किं सर्वत्र पुरोवस्थितं यदस्ति जागृत्येव अभिमन्यते वस्तुतो जागृत स्वप्नयोः भेदः किञ्चित् अत एव इति उक्तं स्वप्नजागरिते स्थाने एकमाहुर्मनीषिणः बहु सम्यक् अस्ति इदानीम् अद्य उपस्थापितम् इतोपि कालः अधिकः नास्ति अत्र यथा स्वप्ने द्वयाभासं स्पन्दते मायया मनः मायया नाम चैतन्यमेव अत्र साक्षी किल चैतन्यम् एष एव एवम् अवस्थारूपेण अवभासते अवस्थारूपेण देशरूपेण कालरूपेण जनरूपेण प्रपञ्चरूपेण स्वयं स्वात्मानम् अवभासते अद्वितीयः अत्रापि अवभासते मध्ये तावत् अत्रापि साक्षी अस्ति किल मध्ये तावत् साक्षी एव विद्यते आभासो नास्ति किमपि साक्षी केवलं वर्तते तस्य एष प्रमाता वर्तते निद्रा इति नाम आरोपः यत्र केवलः साक्षी दृश्यं किमपि नास्ति साक्षी नास्ति इति न भवति तदानीं तस्य साक्षिणी किम् आरोपयति अहं निद्रां करोमि किं करोति निद्रायां किमपि करोति वा
निद्रा मम आगच्छति आगच्छति कोऽर्थः जाग्रत् अपगच्छति इत्यस्य अर्थः अस्ति निद्रा आगच्छति कुतः आगच्छति अकर्मकधातुः किमपि न जाग्रत् नश्यति तस्य स्वयम् एकाकी वर्तते तदानीं तस्मिन् आरोपः एषा निद्रा निद्रायां न किञ्चित् जानामि अस्य अर्थं वदामि वा जाग्रति अन्यथा अन्यथा जानामि तादृशम् अन्यथा ज्ञानं निद्रायां नास्ति इत्यर्थः निद्रायां न किञ्चित् जानामि इत्यस्य अर्थः जानाति वा जागृति साक्ष्यम् एवं प्रपञ्चरूपेण जागृत् प्रपञ्चरूपेण अन्यथा अन्यथा ज्ञानं वर्तते तादृशम् अन्यथा ज्ञानं निद्रायां नास्ति इत्यर्थः निद्रायां न जानामि इत्यस्य कोऽपि अर्थो नास्ति इदानीम् एकवारं भवन्तः सूक्ष्मतमः न जानामि इति पदम् तत्र पश्यतु न जानामि इति बुद्धिर्वर्तेत मनः वर्तेत तदानीं न जानामि जानामि इति भवति यदा मन एव नास्ति तदानीं जानामि न जानामि इत्यस्य कोऽर्थः कुत्र मनः नास्ति सुषुप्तौ निद्रायां मनः नास्ति अतः न जानामि इत्युक्ते इदानीम् अहं पाठं करोमि मनः विद्यते न अत्र विद्यते इति एकीकरोमि अन्यत्र गच्छेत् अन्यत्र मनः अभूवं नाश्रेषम् अस्तु नाम मनः विद्यते मनः विद्यमानेपि मनसि बोधो कदाचित् भवति कदाचित् न भवति तदानीं न जानामि इति अर्थः अस्ति करणं विद्येत करणेन सह ज्ञानं स्यात् वा न वा इति जागृति समीचीनं न जानामि कुतः मनः विद्यते तत्र मन एव नास्ति न जानामि जानामि उभयमपि नास्ति स्वप्ने सुषुप्ति स्वप्ने सुषुप्ति स्वप्ने रात्रौ सुप्यते स्वप्ने इति न स्वप्नः जागृति इति उच्येत स्वप्नेपि रात्रौ सुप्यते स्वप्ने रात्रौ न सुप्तिर्न कुर्यात् इत्यस्ति वा कुतो न भवेत् का सुषुप्ति न स्वप्ने सुषुप्तिर्न भव अवस्थात्रये कल्पना अस्ति यथा जागृति अवस्थात्रये कल्पना स्वप्नेपि दिने प्रातः उत्तिष्ठामि रात्रौ स्वपिमि रात्रौ पुनः कदाचित् मम स्वप्नो भवति इति जागृति इति अभिमन्यमानः स्वप्नमपि एवं कल्पयति न स्वप्नानुभवे स्वप्नो जागृति इत्येव किल स्वप्नानुभवकाले स्वप्नः कथं भवति जागृति इति भवति जागृति यथा यथा कल्पना स्वप्नेपि तथैव भवति अतः इदं जागृत अयं स्वप्नः इति न शक्यते विवेक्तुम् अत्र मया किञ्चित् उपस्थापनम् अन्यस्मिन् दिने विस्तरेण कथयिष्यामि तस्मात् किमपि न जानामि तस्मात् विषयः नास्ति अहम् एकं वदामि चित्तवृत्तिरस्ति मनः अस्ति इति निद्रायां न केनापि शक्यते अनुभवितुम् ओ नास्ति इत्यस्य प्रमाणाभावः नास्ति तावदेव अस्ति इत्यस्य प्रमाणं दद्यात् नास्ति इत्यस्य प्रमाणं नापेक्षितं कुत्रापि अस्ति चेत् प्रमाणं दद्यात् नास्ति इत्यस्य किम् आवश्यकं नास्ति तावदेव प्रमाणाभावः नास्ति अभ्युपगतं लोकदृष्ट्या अध्यारोपितं भवतां तद् मनः अस्ति अवस्था अस्ति देशकालः अस्ति एकैकं विचार्यमाणे कथं भवति अस्माकं बुद्धिः जाग्रदवस्थाविषयेषु इति अनन्तरं ज्ञायते इदानीं वयं सर्वे मिलित्वा इमं प्रपञ्चं पश्यामः इति अस्माकं मनसि अस्ति वस्तुतः यथा स्वप्नः एकस्यैव ग्राह्यः तस्मिन् स्वप्ने अन्यस्य प्रवेशो नास्ति तत्रत्याः सर्वेपि स्वप्नगता एव एवमपि जाग्रत् एकस्यैव दृश्य तत्र दृश्यानां कस्यापि जाग्रत् मम जाग्रत् अस्ति एते सर्वमपि दृश्याः पुनः जाग्रत् पश्यन्ति वा स्वप्नदृश्याः स्वप्नं यथा न पश्यन्ति
जागृदृश्याः पदार्थाः जनाः अपि जागृन् न पश्यन्ति जागृदेव न पश्यन्ति जाग्रस्थं मम जागृति स्थितं प्रपञ्चं कथं पश्यति ते कल्पयति एषः यथा अहं प्रपञ्चं पश्यामि इमे सर्वेपि मिलित्वा एकं प्रपञ्चं पश्यन्ति एषः कल्पना एवम् अवस्थाविषये अस्माकं तां ताम् अवस्थाम् आश्रित्य विचारयिष्यामः अवस्थागतवैशिष्ट्यं प्रपञ्चस्य स्वरूपं प्रपञ्चान्तर्गतानाम् आध्यात्मिक आदिभौतिक आदिदैविकानां सर्वेषामपि निर्णयः अन्ततः अस्य विचारः अस्य निर्णयाय प्रपञ्चनिर्णय अवस्थानिर्णयाय न साक्षिणः स्वरूपं सच्चिदानन्दस्वरूपम् इति निर्णेतुम् एष विषयः उपस्थापितः एषा एका प्रक्रिया अध्यारोपापवादप्रक्रिया इत्यत्र प्रक्रियायामेव अन्तर्गतम् इदानीं जनाः अध्यारोप्य वदन्ति तिस्रः अवस्थाः विद्यन्ते तमनूद्य वयं वर्णयामः तिस्रः अवस्थाः विद्यन्ते अस्तु कथं विद्यते इति एकैकं परीक्षामहे तदानीम् अस्माकं तत्त्वनिर्णयो भवति यद्य किञ्चित् उपस्थापितं अत्यल्पशतांशौ वा विस्तरेण वयम् अत्र पश्यामः चेत् बहु अस्ति एकैकस्मिन्नपि एकैका कथा अस्ति इतः 5 निमेषाः सन्ति भाष्यं पठामि यथा रज्ज्वाङ्कल्पितः सर्पः रज्जुरूपेण अवेक्ष्यमाणः सन् एवं मनः परमार्थविज्ञप्त्यात्मरूपेण अवेक्ष्यमाणं सत् ग्राह्यग्राहकरूपेण द्वयाभासं स्पन्दते अत्र मनः इति चैतन्यमेव मनोरूपेण वर्तते तदेव मनः परमार्थविज्ञप्ति आत्मरूपेण परमार्थविज्ञप्ति नाम परमार्थः अनुभवः साक्षी एव साक्षिरूपेण यदि मनः पश्यति तदेव एवं द्वयं नाम ग्राह्यं ग्राहकं ग्राहकम् इन्द्रियाणि ग्राह्यं प्रपञ्चः एवं ग्राह्यग्राहकरूपेण द्वयाभासं स्पन्दते द्वयाभासं स्पन्दते इत्युक्ते एवं पश्यतु एक धूपः वेगेन एवं चाल्यतां रेखा इव भवति किन्तु यदा अत्र तिष्ठति तदा तत्र तिष्ठति यदा तत्र तिष्ठति एवं मनः वेगेन एवं तत्र अत्र तत्र अत्र हो तत्र पदार्थः अत्र अहं जानामि वस्तुतो यदा पदार्थं ज्ञातुं प्रवर्तते पदार्थरूपेणैव तिष्ठति यदा ज्ञातुम् आगच्छति तद्रूपं त्यजति तथापि अस्माकं भ्रान्तिः तत्र पदार्थो दृष्टः अत्र मनः वर्तते तथा कारणेन तद्वयाभासम् एतत् समीचीनं भाष्यकारेणेव अन्ततो अलातिशान्तिप्रकरणे उच्यते अलातं नाम एवमेव अलातं नाम ज्ञायते किल अलातः अलातशब्दस्य अस्माकं कन्नडभाषायां कोळ्ळि इति वदामः कोळ्ळि नाम दीप्तशलाका सा एवं भ्रमति चेत् चक्राकार एव भवति एवं द्वयाभासं स्पन्दते वस्तुतो मनः इत्युक्ते चैतन्यमेव तदेव प्रपञ्चरूपेण साक्षी स्पन्दते स्वप्ने मायया रज्ज्वामिव सर्पः मायया नाम मिथ्यादृष्टिना तथा तद्वदेव जाग्रद्वयाभासं जागरिते स्पन्दते मायया मनः स्पन्दते इव इत्यर्थः वस्तुतो नाम नैव स्पन्दते चैतन्यं तथैव वर्तते अस्माकं मूलदृष्टेः तत्र एवमस्ति इति अस्माकं मनः एव वयं पश्यामः वस्तुतः तत्र किमपि वस्तु नास्ति एव अग्रे विचारयिष्यामः अद्य पर्याप्तम्